सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। उत्कृष्टस्य क्षेपणम्। रमणमहर्षेः आश्रमस्य समीपे कस्मिंश्चित् ग्रामे कश्चन अध्यापकः निवसति स्म। तस्य गृहे प्रतिदिनं कलहमयं वातावरणं भवति स्म। एतस्मात् जुगुप्सितः सः निर्णीतवान् यत् आत्महत्यया इहलोकव्यापारं समाप्य अशान्तितः मुक्तिः प्राप्तव्या इति। किन्तु आत्महत्यनिर्णयः सुकरः न खलु। परिवारजनानां भविष्यं कीदृशं भवेत् इति चिन्ता तं बहुधा बाधते स्म। अतः आत्महत्यायां प्रवर्तनं कर्तुं सः न शक्नोति स्म। शान्त्या स्थातुमपि न शक्नोति स्म। अतः विषयेऽस्मिन् मार्गदर्शनं प्राप्तुं सः रमणमहर्षेः आश्रमं गतवान्। रमणमहर्षिं दृष्ट्वा स्वस्य स्थितिं समग्रं निवेद्य सः महर्षेः मार्गदर्शनं प्रार्थितवान्। तदवसरे महर्षिः पलाशपर्णैः भोजनपत्रस्य निर्माणे निरतः आसीत्। अध्यापकस्य कथनं सश्रद्धं श्रुत्वा अपि सः किमपि न उक्तवान् एव। किञ्चित् कालं मौनेन उपाविशत् अध्यापकः। अन्ते मौनं भञ्जयन् सः अवदत्, भगवन्, भवान् महता परिश्रमेण एतानि भोजनपत्राणि निर्माति, किन्तु भोजनस्य अनन्तरम् एतानि अवकरकण्डोले क्षिप्यन्ते। अतः एतेषां जीवनं क्षणिकं निरर्थकं च खलु इति। तदा महर्षिः मन्दहासपूर्वकम् अवदत्, भवता युक्तमेव उच्यते। भोजनोत्तरम् एतानि क्षिप्तानि भवन्ति एव, किन्तु पूर्णस्य उपयोगस्य अनन्तरं कस्यचित् वस्तुनः क्षेपणं न दोषाय। योग्यम् उपयोगम् अस्वीकृत्य कस्यचित् वस्तुनः क्षेपणं तु अनुचितम्। भवान् तु विज्ञः, तथापि उपयोगसमाप्तितः पूर्वमेव उत्कृष्टस्य वस्तुनः क्षेपणे उद्युक्तमस्ति भवता इति। एतस्य श्रवणात् सः अध्यापकः स्वस्य अविवेकिताम् अवगतवान्। ततः सः आत्महत्याचिन्तनं परित्यज्य उत्तमजीवनस्य यापने मतिं कृतवान्।